स्वस्ति न इन्द्रो वृथसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वर्षणेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पयौघदे गुपयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः प्रतिशः सन्तु मह्यं विष्णोरराटमसि विष्णोः शक्रैस्तौ विष्णोः शूरसि विष्णुर्ध्रुवोऽसि वैष्णवसि विष्णवे त्वाग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो वरुणो देवता। ॐ सद्यो जातं प्रपद्यामे सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्वा भवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ शिवो नामासि समाधिस्ते वेदा नमस्ते अस्तु मामाहिगुं सेः निवर्तयाम्यायुखेनाद्य यप्रजना यरा यशमोख यशो प्रजास्व यशो वीर्याय विश्वानि दैवसवितरदूरेतानि परासुव जदभद्रं तन्न आसुव द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। सर्वे कां वा एकवेदानां जत्साम सर्वैकमेवेन मे तद्वेधान गुमरसेना विसिञ्चाति। ॐ शान्तिः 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 सर्वा अरिष्ट शान्तिर्भवतु। शाम्ब सदा शिवाय नमः। महा अभिषेकं समर्पयामि। बोलो शंकर भगवान की जय। नमः पार्वती पतये हर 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 महादेव। काल हर कष्ट हर दुख हर दारिद्र हर अरिष्ट हर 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 महादेव। शंभो अनेन कृतेन रुद्राभिषेककर्मणः श्री भवानी शंकरो महारुद्र प्रीयतां नमः। सत्या सन्तु कामाः पूर्णा सन्तु मनोरथः। ॐ अभिषेकान्ते पुनः आचमनीयजलं समर्पयामि। पार्थिवेश्वराय नमः। वस्त्रम् ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय नमो भगवते रुद्राय साम्ब सदा शिवाय नमः। वस्त्रम् यजामहे सुगन्धिं पुष्टिवर्धनं।